अथ जनमङ्गलस्तोत्रम् हरिः ॐ नमो नमः श्रीहरये बुद्धिदाय दयावते भक्तिधर्माङ्गजाताय भक्तकल्पद्रुमाय च सुगन्धपुष्पहाराद्यैर्विविधैरुपहारकैः सम्पूजिताय भक्तौघैः सिताम्बरधराय च नाम्नामष्टोत्तरशतम् चतुर्वर्गमभीत्सताम् सद्यः फलप्रदम् नृणाम् तस्य वक्ष्यामि सत्पतेः अस्य श्रीजनमङ्गलाख्यस्य श्रीहरयष्टोत्तरशतनामस्तोत्रमहामन्त्रस्य शतानन्दऋषिः अनुष्टुप्छन्दः धर्मनन्दन श्रीहरिर्देवता धार्मिक इति बीजम् बृहद्वदधर इति शक्तिः भक्तिनन्दन इति कीलकम् चतुर्वर्गसिद्ध्यर्थे जपे विनियोगः अथ ध्यानम् वर्णिवेशरमणीयदर्शनम् मन्दहासरुचिराणनाम्बुजम् पूजितम् सुरनरोत्तमेर्मुदा धर्मनन्दनमहम् विचिन्तये श्रीकृष्ण श्रीवासुदेवो नरनारायण प्रभुः भक्तिधर्मात्मजो जन्मा कृष्णो नारायणो हरिः हरिकृष्णो घनश्यामो धार्मिको भक्तिनन्दनः बृहद्वतधर शुद्धो राधा कृष्णेश्च दैवतः मरुत्सुतप्रियः काली भैरवाद्यतिभीषणः जितेन्द्रियोजिताहारस्तीव्रवैराग्यास्तिकः योगेश्वरो योगकला प्रवृत्तिरतिधैर्यवान् ज्ञानी परमहंसश्च तीर्थकृत्यर्थिकार्चितः समानिधिः सदोन्निद्रो ध्याननिष्ठस्तपप्रियः सिद्धेश्वरस्वतन्त्रश्च ब्रह्मविद्याप्रवर्तकः पाषण्डोच्छेदनपटुः स्वस्वरूपाचलस्थितिः प्रशान्तमूर्तिः निर्दोषो सुरगुर्वादिमोहनः अतिकारुण्यनयन उद्धवाध्वप्रवर्तकः महारथः साधुशीलः साधुविप्रपूजकः अहिंसयज्ञप्रस्तोता साकार ब्रह्मवर्णनः स्वामिनारायणस्वामी कालदोषनिवारकः सच्छास्त्रव्यसनः सद्यः समाधिस्थितिकारकः कृष्णार्चास्थापनकरः कौलधिट्कलितारकः प्रकाशरूपो निर्दम्बः सर्वजीवहितावहः भक्तिसम्पोषको वाग्मी चतुर्वर्गफलप्रदः निर्मत्सरो भक्तवर्मा बुद्धिदातातिपावनः अबुद्धिर्ब्रह्मधामा दर्शकश्चापराजितः आसमुद्रान्तसत्कीर्तिश्रितसंसृतिमोचनः उदारसहजानन्दः साध्वीधर्मप्रवर्तकः कन्दर्पदर्पदलनो वैष्णवक्रतुकारकः पञ्चायतनसन्मानो निष्टिकव्रतपोषकः प्रगल्भो निःस्पृहः सत्यप्रतिज्ञो भक्तवत्सलः अरोषणो दीर्घदर्शी षडूर्मि विजयक्षमः निरहङ्कृतिरद्रोह ऋजुः सर्वोपकारकः नियामकश्चोपशमस्थितिर्विनयवान् गुरुः अजातवैरे निर्लोभो महापुरुष आत्मदः अखण्डिताशमर्यादो व्याससिद्धान्तबोधकः मनोनिग्रहयुक्तिज्ञो यमदूतविमोचकः पूर्णकामसत्यवादी गुणग्राही गतस्मयः सदाचारप्रियतरः पुण्यश्रवणकीर्तनः सर्वमङ्गलसद्रूप नानागुणविचेष्टितः श्रीकृष्ण श्रीवासुदेवो नरनारायण प्रभुः भक्तिधर्मात्मजो जन्मा कृष्णो नारायणो हरिः हरिकृष्णो घनश्यामो धार्मिको भक्तिनन्दनः बृहद्वतधर शुद्धो राधा कृष्णेश्च दैवतः मरुत्सुतप्रियः काली भैरवाद्यतिभीषणः जितेन्द्रियोजिताहारस्तीव्रवैराग्यास्तिकः योगेश्वरो योगकला प्रवृत्तिरतिधैर्यवान् ज्ञानी परमहंसश्च तीर्थकृत्यर्थिकार्चितः समानिधिः सदोन्निद्रो ध्याननिष्ठस्तपप्रियः सिद्धेश्वरस्वतन्त्रश्च ब्रह्मविद्याप्रवर्तकः पाषण्डोच्छेदनपटुः स्वस्वरूपाचलस्थितिः प्रशान्तमूर्तिः निर्दोषो सुरगुर्वादिमोहनः अतिकारुण्यनयन उद्धवाध्वप्रवर्तकः महारथः साधुशीलः साधुविप्रपूजकः अहिंसयज्ञप्रस्तोता साकार ब्रह्मवर्णनः स्वामिनारायणस्वामी कालदोषनिवारकः सच्छास्त्रव्यसनः सद्यः समाधिस्थितिकारकः कृष्णार्चास्थापनकरः कौलधिट्कलितारकः प्रकाशरूपो निर्दम्बः सर्वजीवहितावहः भक्तिसम्पोषको वाग्मी चतुर्वर्गफलप्रदः निर्मत्सरो भक्तवर्मा बुद्धिदातातिपावनः अबुद्धिर्ब्रह्मधामा दर्शकश्चापराजितः आसमुद्रान्तसत्कीर्तिश्रितसंसृतिमोचनः उदारसहजानन्दः साध्वीधर्मप्रवर्तकः कन्दर्पदर्पदलनो वैष्णवक्रतुकारकः पञ्चायतनसन्मानो निष्टिकव्रतपोषकः प्रगल्भो निःस्पृहः सत्यप्रतिज्ञो भक्तवत्सलः अरोषणो दीर्घदर्शी षडूर्मि विजयक्षमः निरहङ्कृतिरद्रोह ऋजुः सर्वोपकारकः नियामकश्चोपशमस्थितिर्विनयवान् गुरुः अजातवैरे निर्लोभो महापुरुष आत्मदः
अखण्डिताशमर्यादो व्याससिद्धान्तबोधकः मनोनिग्रहयुक्तिज्ञो यमदूतविमोचकः पूर्णकामसत्यवादी गुणग्राही गतस्मयः सदाचारप्रियतरः पुण्यश्रवणकीर्तनः सर्वमङ्गलसद्रूपो नानागुणविचेष्टितः श्रीकृष्ण श्रीवासुदेवो नरनारायणः प्रभुः भक्तिधर्मात्मजो जन्मा कृष्णो नारायणो हरिः हरिकृष्णो घनश्यामो धार्मिको भक्तिनन्दनः बृहद्वतधरशुद्धो राधा कृष्णेष्टदैवतः मरुत्सुतप्रियःकाली भैरवाद्यतिभीषणः जितेन्द्रियो जिताहारस्तीव्रवैराग्य आस्तिकः योगेश्वरो योगकला प्रवृत्तिरतिधैर्यवान् ज्ञानी परमहंसश्च तीर्थकृत्तेऽर्थिकार्चितः क्षमानिधिः सदोन्निद्रो ज्ञाननिष्ठस्तपः प्रियः सिद्धेश्वरस्वतन्त्रश्च ब्रह्मविद्याप्रवर्तकः पाषण्डोच्छेदनपटुः स्वस्वरूपाचलस्थितिः प्रशान्तमूर्ति निर्दोषो सुरगुर्वादिमोहनः अतिकारुण्यनयन उद्धवाध्वप्रवर्तकः महारथः साधुशीलः साधुविप्रपूजकः अहिंसयज्ञप्रस्तोता साकार ब्रह्मवर्णनः स्वामिनारायणस्वामी कालदोषनिवारकः सच्छास्त्रव्यसनः सद्यः समाधिस्थितिकारकः कृष्णार्चास्थापनकरः कौलधिट्कलितारकः प्रकाशरूपो निर्दम्बः सर्वजीवहितावहः भक्तिसम्पोषको वाग्मी चतुर्वर्गफलप्रदः निर्मत्सरो भक्तवर्मा बुद्धिदातातिपावनः अबुद्धिर्ब्रह्मधामा दर्शकश्चापराजितः आसमुद्रान्तसत्कीर्तिश्रितसंसृतिमोचनः उदारसहजानन्दः साध्वीधर्मप्रवर्तकः कन्दर्पदर्पदलनो वैष्णवक्रतुकारकः पञ्चायतनसन्मानो निष्टिकव्रतपोषकः प्रगल्भो निःस्पृहः सत्यप्रतिज्ञो भक्तवत्सलः अरोषणो दीर्घदर्शी षडूर्मि विजयक्षमः निरहङ्कृतिरद्रोह ऋजुः सर्वोपकारकः नियामकश्चोपशमस्थितिर्विनयवान् गुरुः अजातवैरे निर्लोभो महापुरुष आत्मदः अखण्डिताशमर्यादो व्याससिद्धान्तबोधकः मनोनिग्रहयुक्तिज्ञो यमदूतविमोचकः पूर्णकामसत्यवादी गुणग्राही गतस्मयः सदाचारप्रियतरः पुण्यश्रवणकीर्तनः सर्वमङ्गलसद्रूप नानागुणविचेष्टितः श्रीकृष्ण श्रीवासुदेवो नरनारायणः प्रभुः भक्तिधर्मात्मजो जन्मा कृष्णो नारायणो हरिः हरिकृष्णो घनश्यामो धार्मिको भक्तिनन्दनः बृहद्वतधरशुद्धो राधा कृष्णेष्टदैवतः मरुत्सुतप्रियःकाली भैरवाद्यतिभीषणः जितेन्द्रियो जिताहारस्तीव्रवैराग्य आस्तिकः योगेश्वरो योगकला प्रवृत्तिरतिधैर्यवान् ज्ञानी परमहंसश्च तीर्थकृत्तेऽर्थिकार्चितः क्षमानिधिः सदोन्निद्रो ज्ञाननिष्ठस्तपः प्रियः सिद्धेश्वरस्वतन्त्रश्च ब्रह्मविद्याप्रवर्तकः पाषण्डोच्छेदनपटुः स्वस्वरूपाचलस्थितिः प्रशान्तमूर्ति निर्दोषो सुरगुर्वादिमोहनः अतिकारुण्यनयन उद्धवाध्वप्रवर्तकः महारथः साधुशीलः साधुविप्रपूजकः अहिंसयज्ञप्रस्तोता साकार ब्रह्मवर्णनः स्वामिनारायणस्वामी कालदोषनिवारकः सच्छास्त्रव्यसनः सद्यः समाधिस्थितिकारकः कृष्णार्चास्थापनकरः कौलधिट्कलितारकः प्रकाशरूपो निर्दम्बः सर्वजीवहितावहः भक्तिसम्पोषको वाग्मी चतुर्वर्गफलप्रदः निर्मत्सरो भक्तवर्मा बुद्धिदातातिपावनः अबुद्धिर्ब्रह्मधामा दर्शकश्चापराजितः आसमुद्रान्तसत्कीर्तिश्रितसंसृतिमोचनः उदारसहजानन्दः साध्वीधर्मप्रवर्तकः कन्दर्पदर्पदलनो वैष्णवक्रतुकारकः पञ्चायतनसन्मानो निष्टिकव्रतपोषकः प्रगल्भो निःस्पृहः सत्यप्रतिज्ञो भक्तवत्सलः अरोषणो दीर्घदर्शी षडूर्मि विजयक्षमः निरहङ्कृतिरद्रोह ऋजुः सर्वोपकारकः नियामकश्चोपशमस्थितिर्विनयवान् गुरुः अजातवैरे निर्लोभो महापुरुष आत्मदः अखण्डिताशमर्यादो व्याससिद्धान्तबोधकः मनोनिग्रहयुक्तिज्ञो यमदूतविमोचकः पूर्णकामसत्यवादी गुणग्राही गतस्मयः सदाचारप्रियतरः पुण्यश्रवणकीर्तनः सर्वमङ्गलसद्रूप नानागुणविचेष्टितः श्रीकृष्ण श्रीवासुदेवो नरनारायणः प्रभुः भक्तिधर्मात्मजो जन्मा कृष्णो नारायणो हरिः हरिकृष्णो घनश्यामो धार्मिको भक्तिनन्दनः बृहद्वतधरशुद्धो राधा कृष्णेष्टदैवतः
मरुत्सुत प्रिय काली भैरवाद्यतिभीषण जितेन्द्रियोजिताहारस्तीव्र वैराग्य आस्तिकः योगेश्वरो योग कला प्रवृत्तिरतिधैर्यवान् ज्ञानी परमहंसश्च तीर्थकृत्यर्थिकार्चितः शमानिधि सदोर्निद्रो ज्ञाननिष्ठस्तपः प्रियः सिद्धेश्वर स्वतन्त्रश्च ब्रह्म विद्या प्रवर्तकः पाषण्डो चेतनपटुः स्वस्वरूपाचलस्थितिः प्रशान्तमूर्ति निर्दोषो सुरगुर्वादिमोहनः अतिकारुण्य नयन उद्धवाद्वप्रवर्तकः महारथः साधुशीलः साधु विप्रपूजकः अहिंसयज्ञ प्रस्तोता साकार ब्रह्मवर्णनः स्वामी नारायण स्वामी कालदोष निवारकः सच्छास्त्रव्यसनः सद्यः समाधिस्थितिकारकः कृष्णार्चास्थापनकरः कौलधिट्कलितारकः प्रकाशरूपो निर्दम्बः सर्वजीवहितावहः भक्तिसम्पोषको वाग्मी चतुर्वर्गफलप्रदः निर्मत्सरो भक्तवर्मा बुद्धिदातातिपावनः अबुद्धिर्ब्रह्मधाम दर्शकश्चापराजितः आसमुद्रान्तसत्कीर्तिश्रितसंसृतिमोचनः उदारसहजानन्दः साध्वीधर्मप्रवर्तकः कन्दर्पदर्पदलनो वैष्णवकृतुकारकः पञ्चायतनसन्मानो निष्टिकव्रतपोषकः प्रगल्भो निःस्पृहः सत्यप्रतिज्ञो भक्तवत्सलः अरोषणो दीर्घदर्शी षडूर्मि विजयक्षमः निरहङ्कृतिरद्रोह ऋजुः सर्वोपकारकः नियामकश्चोपशमस्थितिर्विनयवान् गुरुः अजातवैरी निर्लोभो महापुरुष आत्मदः अखण्डिताशमर्यादो व्याससिद्धान्तबोधकः मनोनिग्रहयुक्तिज्ञो यमदूतविमोचकः पूर्णकामसत्यवादी गुणग्राही गतस्मयः सदाचारप्रियतरः पुण्यश्रवणकीर्तनः सर्वमङ्गलसद्रूप नानागुणविचेष्टितः श्रीकृष्ण श्रीवासुदेवो नरनारायण प्रभुः भक्तिधर्मात्मजो जन्मा कृष्णो नारायणो हरिः हरिकृष्णो घनश्यामो धार्मिको भक्तिनन्दनः बृहद्वतधरः शुद्धो राधा कृष्णेश्च दैवतः मरुत्सुत प्रियः काली भैरवाद्यतिभीषणः जितेन्द्रियोजिताहारस्तीव्र वैराग्य आस्तिकः योगेश्वरो योग कला प्रवृत्तिरतिधैर्यवान् ज्ञानी परमहंसश्च तीर्थकृत्यर्थिकार्चितः शमानिधिः सदोर्निद्रो ज्ञाननिष्ठस्तपः प्रियः सिद्धेश्वर स्वतन्त्रश्च ब्रह्म विद्या प्रवर्तकः पाषण्डो चेतनपटुः स्वस्वरूपाचलस्थितिः प्रशान्तमूर्ति निर्दोषो सुरगुर्वादिमोहनः अतिकारुण्य नयन उद्धवाद्वप्रवर्तकः महारथः साधुशीलः साधु विप्रपूजकः अहिंसयज्ञ प्रस्तोता साकार ब्रह्मवर्णनः स्वामी नारायण स्वामी कालदोष निवारकः सच्छास्त्रव्यसनः सद्यः समाधिस्थितिकारकः कृष्णार्चास्थापनकरः कौलधिट्कलितारकः प्रकाशरूपो निर्दम्बः सर्वजीवहितावहः भक्तिसम्पोषको वाग्मी चतुर्वर्गफलप्रदः निर्मत्सरो भक्तवर्मा बुद्धिदातातिपावनः अबुद्धिर्ब्रह्मधाम दर्शकश्चापराजितः आसमुद्रान्तसत्कीर्तिश्रितसंसृतिमोचनः उदारसहजानन्दः साध्वीधर्मप्रवर्तकः कन्दर्पदर्पदलनो वैष्णवकृतुकारकः पञ्चायतनसन्मानो निष्टिकव्रतपोषकः प्रगल्भो निःस्पृहः सत्यप्रतिज्ञो भक्तवत्सलः अरोषणो दीर्घदर्शी षडूर्मि विजयक्षमः निरहङ्कृतिरद्रोह ऋजुः सर्वोपकारकः नियामकश्चोपशमस्थितिर्विनयवान् गुरुः अजातवैरी निर्लोभो महापुरुष आत्मदः अखण्डिताशमर्यादो व्याससिद्धान्तबोधकः मनोनिग्रहयुक्तिज्ञो यमदूतविमोचकः पूर्णकामसत्यवादी गुणग्राही गतस्मयः सदाचारप्रियतरः पुण्यश्रवणकीर्तनः सर्वमङ्गलसद्रूप नानागुणविचेष्टितः श्रीकृष्ण श्रीवासुदेवो नरनारायण प्रभुः भक्तिधर्मात्मजो जन्मा कृष्णो नारायणो हरिः हरिकृष्णो घनश्यामो धार्मिको भक्तिनन्दनः बृहद्वतधरः शुद्धो राधा कृष्णेश्च दैवतः मरुत्सुत प्रियः काली भैरवाद्यतिभीषणः जितेन्द्रियोजिताहारस्तीव्र वैराग्य आस्तिकः योगेश्वरो योग कला प्रवृत्तिरतिधैर्यवान् ज्ञानी परमहंसश्च तीर्थकृत्यर्थिकार्चितः शमानिधिः सदोर्निद्रो ज्ञाननिष्ठस्तपः प्रियः सिद्धेश्वर स्वतन्त्रश्च ब्रह्म विद्या प्रवर्तकः पाषण्डो चेतनपटुः स्वस्वरूपाचलस्थितिः प्रशान्तमूर्ति निर्दोषो सुरगुर्वादिमोहनः अतिकारुण्य नयन उद्धवाद्वप्रवर्तकः महारथः साधुशीलः साधु विप्रपूजकः अहिंसयज्ञ प्रस्तोता साकार ब्रह्मवर्णनः स्वामी नारायण स्वामी कालदोष निवारकः सच्छास्त्रव्यसनः सद्यः समाधिस्थितिकारकः कृष्णार्चास्थापनकरः कौलधिट्कलितारकः
प्रकाशरूपो निर्दम्बः सर्वजीवहितावहः भक्तिसंपोषको वाग्मी चतुर्वर्गफलप्रदः निर्मत्सरो भक्तवर्मा बुद्धिदाताधिपावनः अबुद्धिर्ब्रह्मधामा दर्शकश्चापराजितः आसमुद्रान्तसत्कीर्तिश्रितसंसृतिमोचनः उदारसहजानन्दः साध्वीधर्मप्रवर्तकः कन्दर्पदर्पदलनो वैष्णवक्रतुकारकः पञ्चायतनसन्मानो निष्टिकव्रतपोषकः प्रगल्भो निःस्पृहः सत्यप्रतिज्ञो भक्तवत्सलः अरोषणो दीर्घदर्शी षडूर्मि विजयक्षमः निरहङ्कृतिरद्रोह ऋजुः सर्वोपकारकः नियामकश्चोपशमस्थितिर्विनयवान् गुरुः अजातवैरी निर्लोभो महापुरुष आत्मदः अखण्डिताशमर्यादो व्याससिद्धान्तबोधकः मनोनिग्रहयुक्तिज्ञो यमदूतविमोचकः पूर्णकामसत्यवादी गुणग्राही गतस्मयः सदाचारप्रियतरः पुण्यश्रवणकीर्तनः सर्वमङ्गलसद्रूप नानागुणविचेष्टितः श्रीकृष्ण श्रीवासुदेवो नरनारायणः प्रभुः भक्तिधर्मात्मजो जन्मा कृष्णो नारायणो हरिः हरिकृष्णो घनश्यामो धार्मिको भक्तिनन्दनः बृहद्वतधरः शुद्धो राधा कृष्णेष्टदैवतः मरुत्सुतप्रियः काली भैरवाद्यतिभीषणः जितेन्द्रियो जिताहारस्तीव्रवैराग्यास्तिकः योगेश्वरो योगकला प्रवृत्तिरतिधैर्यवान् ज्ञानी परमहंसश्च तीर्थकृत्यर्थिकार्चितः क्षमानिधिः सदोन्निद्रो ज्ञाननिष्ठस्तः प्रियः सिद्धेश्वरस्वतन्त्रश्च ब्रह्मविद्याप्रवर्तकः पाषण्डोचेदनपटुः स्वस्वरूपाचलस्थितिः प्रशान्तमूर्ति निर्दोषो सुरगुर्वादिमोहनः अतिकारुण्यनयन उद्धवाध्वप्रवर्तकः महारथः साधुशीलः साधुविप्रप्रपूजकः अहिंसयज्ञप्रस्तोता साकार ब्रह्मवर्णनः स्वामिनारायणस्वामी कालदोषनिवारकः सच्छास्त्रव्यसनः सद्यः समाधिस्थितिकारकः कृष्णार्चास्थापनकरः कौलधिट्कलितारकः प्रकाशरूपो निर्दम्बः सर्वजीवहितावहः भक्तिसंपोषको वाग्मी चतुर्वर्गफलप्रदः निर्मत्सरो भक्तवर्मा बुद्धिदाताधिपावनः अबुद्धिर्ब्रह्मधामा दर्शकश्चापराजितः आसमुद्रान्तसत्कीर्तिश्रितसंसृतिमोचनः उदारसहजानन्दः साध्वीधर्मप्रवर्तकः कन्दर्पदर्पदलनो वैष्णवक्रतुकारकः पञ्चायतनसन्मानो निष्टिकव्रतपोषकः प्रगल्भो निःस्पृहः सत्यप्रतिज्ञो भक्तवत्सलः अरोषणो दीर्घदर्शी षडूर्मि विजयक्षमः निरहङ्कृतिरद्रोह ऋजुः सर्वोपकारकः नियामकश्चोपशमस्थितिर्विनयवान् गुरुः अजातवैरी निर्लोभो महापुरुष आत्मदः अखण्डिताशमर्यादो व्याससिद्धान्तबोधकः मनोनिग्रहयुक्तिज्ञो यमदूतविमोचकः पूर्णकामसत्यवादी गुणग्राही गतस्मयः सदाचारप्रियतरः पुण्यश्रवणकीर्तनः सर्वमङ्गलसद्रूप नानागुणविचेष्टितः श्रीकृष्ण श्रीवासुदेवो नरनारायणः प्रभुः भक्तिधर्मात्मजो जन्मा कृष्णो नारायणो हरिः हरिकृष्णो घनश्यामो धार्मिको भक्तिनन्दनः बृहद्वतधरः शुद्धो राधा कृष्णेष्टदैवतः मरुत्सुतप्रियः काली भैरवाद्यतिभीषणः जितेन्द्रियो जिताहारस्तीव्रवैराग्यास्तिकः योगेश्वरो योगकला प्रवृत्तिरतिधैर्यवान् ज्ञानी परमहंसश्च तीर्थकृत्यर्थिकार्चितः क्षमानिधिः सदोन्निद्रो ज्ञाननिष्ठस्तः प्रियः सिद्धेश्वरस्वतन्त्रश्च ब्रह्मविद्याप्रवर्तकः पाषण्डोचेदनपटुः स्वस्वरूपाचलस्थितिः प्रशान्तमूर्ति निर्दोषो सुरगुर्वादिमोहनः अतिकारुण्यनयन उद्धवाध्वप्रवर्तकः महारथः साधुशीलः साधुविप्रप्रपूजकः अहिंसयज्ञप्रस्तोता साकार ब्रह्मवर्णनः स्वामिनारायणस्वामी कालदोषनिवारकः सच्छास्त्रव्यसनः सद्यः समाधिस्थितिकारकः कृष्णार्चास्थापनकरः कौलधिट्कलितारकः प्रकाशरूपो निर्दम्बः सर्वजीवहितावहः भक्तिसंपोषको वाग्मी चतुर्वर्गफलप्रदः निर्मत्सरो भक्तवर्मा बुद्धिदाताधिपावनः अबुद्धिर्ब्रह्मधामा दर्शकश्चापराजितः आसमुद्रान्तसत्कीर्तिश्रितसंसृतिमोचनः उदारसहजानन्दः साध्वीधर्मप्रवर्तकः कन्दर्पदर्पदलनो वैष्णवक्रतुकारकः पञ्चायतनसन्मानो निष्टिकव्रतपोषकः प्रगल्भो निःस्पृहः सत्यप्रतिज्ञो भक्तवत्सलः अरोषणो दीर्घदर्शी षडूर्मि विजयक्षमः निरहङ्कृतिरद्रोह ऋजुः सर्वोपकारकः नियामकश्चोपशमस्थितिर्विनयवान् गुरुः अजातवैरी निर्लोभो महापुरुष आत्मदः अखण्डिताशमर्यादो व्याससिद्धान्तबोधकः
मनो निग्रह युक्तिज्ञो यमदूत विमोचकः पूर्णकाम सत्यवादी गुणग्राही गतस्मयः सदाचार प्रियतरः पुण्यश्रवणकीर्तनः सर्वमंगल सद्रूप नाना गुण विचेष्टितः श्रीकृष्ण श्रीवासुदेवो नरनारायण प्रभुः भक्तिधर्मात्मजो जन्मा कृष्णो नारायणो हरिः हरे कृष्णो घनश्यामो धार्मिको भक्तिनन्दनः बृहद्वतधर शुद्धो राधा कृष्णेश्च दैवतः मरुत्सुत प्रियकाले भैरवाद्यतिभीषणः जितेन्द्रियो जिताहारस्तीव्रवैराग्य आस्तिकः योगेश्वरो योगकला प्रवृत्तिरतिधैर्यवान् ज्ञानी परमहंसश्च तीर्थकृत्यर्थिकार्चितः क्षमानिधि सदोन्निद्रो ज्ञाननिष्ठस्तः प्रियः सिद्धेश्वर स्वतन्त्रश्च ब्रह्म विद्या प्रवर्तकः पाषण्डोच्छेदनपटुस्वस्वरूपाचलस्थितिः प्रशान्तमूर्ति निर्दोषो सुरगुर्वादिमोहनः अतिकारुण्यनयन उद्धवाध्वप्रवर्तकः महारथसाधुशीलः साधुविप्रप्रपूजकः अहिंसयज्ञप्रस्तोता साकार ब्रह्मवर्णनः स्वामिनारायणस्वामी कालदोषनिवारकः सच्छास्त्रव्यसनः सद्यः समाधिस्थितिकारकः कृष्णार्चास्थापनकरः कौलधिट्कलितारकः प्रकाशरूपो निर्दम्बः सर्वजीवहितावहः भक्तिसम्पोषको वाग्मी चतुर्वर्गफलप्रदः निर्मत्सरो भक्तवर्मा बुद्धिदातातिपावनः अबुद्धिर्ब्रह्मधाम दर्शकश्चापराजितः आसमुद्रान्तसत्कीर्तिश्रितसंसृतिमोचनः उदारसहजानन्दः साध्वीधर्मप्रवर्तकः कन्दर्पदर्पदलनो वैष्णवक्रतुकारकः पञ्चायतनसन्मानो निष्टिकव्रतपोषकः प्रगल्भो निःस्पृहः सत्यप्रतिज्ञो भक्तवत्सलः अरोषणो दीर्घदर्शी षडूर्मि विजयक्षमः निरहङ्कृतिरद्रोह ऋजुः सर्वोपकारकः नियामकश्चोपशमस्थितिर्विनयवान् गुरुः अजातवैरे निर्लोभो महापुरुष आत्मदः अखण्डिताशमर्यादो व्याससिद्धान्तबोधकः मनो निग्रह युक्तिज्ञो यमदूतविमोचकः पूर्णकामसत्यवादी गुणग्राही गतस्मयः सदाचार प्रियतरः पुण्यश्रवणकीर्तनः सर्वमंगल सद्रूप नाना गुण विचेष्टितः श्रीकृष्ण श्रीवासुदेवो नरनारायण प्रभुः भक्तिधर्मात्मजो जन्मा कृष्णो नारायणो हरिः हरे कृष्णो घनश्यामो धार्मिको भक्तिनन्दनः बृहद्वतधर शुद्धो राधा कृष्णेश्च दैवतः मरुत्सुत प्रियकाले भैरवाद्यतिभीषणः जितेन्द्रियो जिताहारस्तीव्रवैराग्य आस्तिकः योगेश्वरो योगकला प्रवृत्तिरतिधैर्यवान् ज्ञानी परमहंसश्च तीर्थकृत्यर्थिकार्चितः क्षमानिधि सदोन्निद्रो ज्ञाननिष्ठस्तः प्रियः सिद्धेश्वर स्वतन्त्रश्च ब्रह्म विद्या प्रवर्तकः पाषण्डोच्छेदनपटुस्वस्वरूपाचलस्थितिः प्रशान्तमूर्ति निर्दोषो सुरगुर्वादिमोहनः अतिकारुण्यनयन उद्धवाध्वप्रवर्तकः महारथसाधुशीलः साधुविप्रप्रपूजकः अहिंसयज्ञप्रस्तोता साकार ब्रह्मवर्णनः स्वामिनारायणस्वामी कालदोषनिवारकः सच्छास्त्रव्यसनः सद्यः समाधिस्थितिकारकः कृष्णार्चास्थापनकरः कौलधिट्कलितारकः प्रकाशरूपो निर्दम्बः सर्वजीवहितावहः भक्तिसम्पोषको वाग्मी चतुर्वर्गफलप्रदः निर्मत्सरो भक्तवर्मा बुद्धिदातातिपावनः अबुद्धिर्ब्रह्मधाम दर्शकश्चापराजितः आसमुद्रान्तसत्कीर्तिश्रितसंसृतिमोचनः उदारसहजानन्दः साध्वीधर्मप्रवर्तकः कन्दर्पदर्पदलनो वैष्णवक्रतुकारकः पञ्चायतनसन्मानो निष्टिकव्रतपोषकः प्रगल्भो निःस्पृहः सत्यप्रतिज्ञो भक्तवत्सलः अरोषणो दीर्घदर्शी षडूर्मि विजयक्षमः निरहङ्कृतिरद्रोह ऋजुः सर्वोपकारकः नियामकश्चोपशमस्थितिर्विनयवान् गुरुः अजातवैरे निर्लोभो महापुरुष आत्मदः अखण्डिताशमर्यादो व्याससिद्धान्तबोधकः मनो निग्रह युक्तिज्ञो यमदूत विमोचकः पूर्णकामसत्यवादी गुणग्राही गतस्मयः सदाचार प्रियतरः पुण्यश्रवणकीर्तनः सर्वमंगल सद्रूप नाना गुण विचेष्टितः इत्येतत् परमं स्तोत्रं जनमङ्गलसंहितम् यः पठेत् तेन पठितं भवेत् वै सर्वमङ्गलम् यः पठेत् शृणुयात् भक्त्या त्रिकालं श्रावयेच्च वा एतत्तस्येतु पापानि नश्येयुः किल सर्वशः एतत् संसेवमानानां पुरुषार्थचतुष्टये दुर्लभं नास्ति किमपि हरिकृष्णप्रसादतः भूतप्रेतपिशाचानां डाकिनी ब्रह्मरक्षसाम् योगिनीनां तथा बालग्रहादीनामुपद्रवः अपिचारो रिपुक्रूतो रोगश्चान्योपिपद्रवः अयुतावर्तनादस्य नश्यत्येव न संशयः दशावृत्त्या प्रतिदिनम् अस्याभीष्टं सुखं भवेत्।
గృహీభిశ్చాపి పఠనీయమిదం తతః ఇది శ్రీశతానందమునివిరచితం శ్రీజనమంగళాఖ్యం శ్రీహరయస్తోత్రశతనామస్తోత్రం సంపూర్ణం. సహజానందస్వామి మహారాజ నీ జై.